नमस्कारः संस्कृतभारत्याः पत्राचारद्वारा संस्कृतम् इति अस्मिन् पाठ्यक्रमे कोविदः इति पाठ्यपुस्तकस्य आधारेण प्रचलिते अस्मिन् कालांशे भवतां सर्वेषां स्वागतम् अद्य अस्मिन् कालांशे वयं सप्तमपाठस्य द्वितीयं भागं पठामः अस्मिन् भागे विशेषविषयाः अर्थात विशेषः बिन्दुः कश्चन वर्तते पूर्वपाठे अलङ्कारस्य यः विषयः आसीत् तस्य विषयस्य किञ्चित् अग्रे अस्माकम् अस्मिन् पाठे विद्यते गतपाठे अलङ्काराणां भेदान् पठितवन्तः तत्र प्रमुखतया भागद्वयम् अस्माभिः प्राप्तं शब्दालङ्कारः अर्थालङ्कारश्च पुनः अर्थालंकारस्य अस्माभिः भेदाः प्राप्तः तत्र उपमा अलंकारस्य विषये अस्माभिः सामान्यं एकं दर्शनं प्राप्तम् इदानीं अर्थालंकारस्य एव अन्यं विभागं पश्यामः कहाँ सः विभागः तस्य ज्ञानात् प्राक् वयम् किञ्चित वाक्यानां प्रयोगं पश्यामः प्रयोगस्य आधारेण वयं कः अलङ्कारः इत्यपि जानीमः अत्र प्रथमम् एकं पदं वर्तते मुखचन्द्रः मुखचन्द्रः इति एतस्य पदस्य यदा वयं विश्लेषणं कुर्मः तदा एवं भवति मुखम् एव चंद्र अर्थात चन्द्रः चिंतयु एक मुखं भवतां सम्मुखे वर्तते तस्य मुखस्य लावण्यं तस्य मुखस्य सौंदर्य साक्षात् चंद्र इव अत्र चन्द्रः चंद्र इति प्रयोग न दृश्य अत्र मुखम एव चंद्र अर्थात मुखम चंद्र तस्य उपमा न दृश्य है चंद्र मुखम एव चंद्र उपमेय उपमान अत्र उभयो अभेद दृश्य है उभयो भेद नास्ति अतः मुखम एव इति एतस्य पदस्य व्याख्यानं वयं प्राप्तुं शक्नुमः यदा वयम् उपमालङ्कारं पठितवन्तः तत्र वाक्यं कथमासीत् यथा चन्द्रमुखं तत्र मुखं चन्द्रः इव सादृश्यं दर्शयति स्म मुखस्य पुनः चन्द्रस्य किञ्चित भेदः अस्ति चेद अपि उभयौ मध्ये इव इत्यस्य प्रयोगेण सादृश्यं दर्शयतिस्म किन्तु अत्रा मुखं एव चन्द्रः यः चित्रे अस्ति सः एव एषः अर्थात सः एव तस्य भेदः न दृश्यते अभेदः ततः एव इत्यस्य प्रयोगः अत्र दृश्यते द्वितीयं वाक्यं यदा पश्यामः इतोपि किञ्चित् स्पष्टता भविष्यति अयं राजा परमेश्वरः इति एतत् वाक्यं वर्तते अस्मिन् वाक्ये यः राजा अस्ति सः एव परमेश्वरः यद्यपि परमेश्वरः इति वयम् भिन्नः इति चिन्तयामः परमेश्वरस्य स्वरूपं भिन्नमस्ति किन्तु यः राजा अस्ति तस्मिन् परमेश्वरस्य सम्पूर्णः गुणः अस्ति अतः परमेश्वरः तथा राजा उभयोः अभेदः वर्तते अतः एव इत्यस्य प्रयोगेण वयं अयं राजा परमेश्वरः इति अभेदं कल्पयित्वा एतस्य वाक्यस्य रचनां कृतवन्तः अनन्तरं तृतीयं वाक्यं पश्यामः अहं देवस्य पादाम्बुजं नमामि अत्र पादाम्बुजम् अस्मिन् पदे रेखाङ्कितम् अभवत् एतस्य यदा वयं विश्लेषणं कुर्मः एवं प्राप्यते पादः एव अम्बुजः अर्थात् पादः इत्यस्य अर्थः वयम् अर्थं जानीमः अम्बुजः एतस्य पदस्य अर्थः भवति कमलम् अर्थात्

रूपकम् इति रूपक अलङ्कारः अर्थात् सारांशरूपेण वयं ज्ञातुं शक्नुमः यदि उपमेयस्य तथा उपमानस्य अभेदः दृश्यते अर्थात् उभयुः भेदः नास्ति तदा रूपक अलङ्कारः तत्र भवति अर्थात् एतस्य अभेदं दर्शयितुम् एकस्य पदस्य तत्र प्रयोगः भवति तत्पदं भवति एवं वयं रूपक अलङ्कारस्य परिचयं प्राप्तुं शक्नुमः इदानीं किञ्चित् अस्माकं पुस्तके अत्र पञ्चचत्वारिंशदधिक एकशततमे पृष्ठे विशेषविषयः तत्र अलङ्कारः इति विषयः अस्ति अत्र कानिचन वाक्यानि सन्ति वयं देशाम वाक्यानां विश्लेषणं कृत्वा पश्यामः कथं एतेषु वाक्येषु रूपक अलंकारस्य प्रसक्तिः दृश्यते पश्यामः तस्याः करकिसलयः कोमलः अत्र करकिसलयः इति एकं पदं वर्तते तस्य अर्थः एवं वर्तते करह एव किसलयः अत्र करह इत्यस्य अर्थः सामान्यमेव यतोहि करह इत्यस्य हस्तः इति अर्थः आगच्छति पुनः किसलयः किसलयः इत्यस्य अर्थः भवति यत् कमलपुष्पस्य अन्तस्थः एकः भागः अतः अत्र वदति करः कमलपुष्पस्य అంతస్థ భాగ అస్తి తాదృశా అత్రి సామ్యం దర్శయతిలంకార్యమాద ఉభయమధ్యే అనంతరం ద్వితీయం పశ్యాము అహం వచనకై అర్చయామి అచనకైతే ఎక్కం పదం వర్త एतस्य विश्लेषणं पश्यामः वचनानि एव कुसुमानि अर्थात् यस्य वचनम् एव कुसुमवद् भवति साक्षात् कुसुमं यथा भवति कुसुमं दृष्ट्वा पुष्पं दृष्ट्वा अस्माकं मनसि यथा आनन्दः भवति यथा अस्माकं मनः तत्र गच्छति तथैव कस्यापि वचनं श्रुत्वा अपि मनः उत्फुल्लितं भवति अतः कुसुमं तथा वचनम् उभयुः अभेदः दर्शितः एवम् अत्र रूपकालङ्कारस्य आगमनं भवति पुनः तृतीयं वाक्यं पश्यामः तत् वदनसरोजं पश्य अत्र वदनम् एव सरोजं वदनसरोजम् इति पदं यदा स्वीकुर्मः वदनम् एव सरोजम् अत्र सरोजं तथा वदनम् उभयुः अभेदतायाः कारणात् रूपकालङ्कारस्य उत्पत्तिः अनन्तरं चतुर्थं पश्यामः इयं लक्ष्मीः अस्ति अत्र तथा लक्ष्मीः यदा वयम् एकां बालिकां दृष्ट्वा वदामः सा लक्ष्मी तदा लक्ष्म्याः स्वरूपं लक्ष्म्याः गुणाः तस्यां निहिताः भवन्ति इति वयं चिन्तयामः तथा यदा वदामः अभेदं कल्पयित्वा यदा वदामः तत्र रूपकालङ्कारस्य प्रसक्तिः भवति इयम् एव लक्ष्मीः अर्थात् या लक्ष्मी अस्माभिः चिन्तिता सा लक्ष्मीः इयम् एव इति अभेदः दृश्यते पुनः मनोभित्तौ तत् चित्रम् अद्यापि अस्ति मनोभित्तौ अत्र मनः इति भिन्नं पदम् भित्तिः इति भिन्नं पदं दृश्यते किन्तु अस्मिन् वाक्ये मनोभित्तौ इत्यस्य प्रयोगस्य यदि वयम विश्लेषणं कुर्मः तर्हि मनः एव भित्तिः इति वयम द्रष्टुं शक्नुमः मनः तथा भित्तिः उभयोः अभेदता अत्र प्रकटिता अनंतरम षष्ठम वाक्यम पश्याम पुण्यसूत्रम अवलंब्य जीवा पुण्यसूत्रम इत्यस्य समानार्थे एव प्रयोग पुण्यम एव सूत्रम अर्थात अभेदता सूत्रम तथा पुण्यम उभयोः अभेदता अस्मिन् वाक्ये अपि दृश्यते अतः रूपक रूप का आलंकारिक यात्रा प्रसक्ति ही दृश्यते अनंतरम् सप्तमेवाक्ये सह सेवा व्रतम् आचरिति सेवा एव व्रतम् अर्थात तस्य यद् व्रतम् तत् सेवा अर्थात सेवा व्रतम् उभयो हो अभेदत्वेन स्वीकृत्या सह आचरिति अतः हा सेवा व्रतम् इति रूपकालङ्कारस्य प्रयोगः अनन्तरम् एवं वयं जानीमः यदा अभेदः उपमान उपमेययोः अभेदः यदा भवति तदा रूपकालङ्कारः भवति सर्वदा स्मर्तव्यम् एव इति यदा आगच्छति तदा अभेदस्य स्वरूपं भवति अभेदस्य स्वरूपम् अर्थात् रूपकालङ्कारः इति इदानीं वयं एकम नूतनम अलंकारं पठामः अस्य अलंकारस्य नाम भवति अतिशयुक्ति इति अतिशयुक्ति इति इत्यनेन अस्माकं सामान्यं ज्ञानं भवति अतिशयुक्ति अर्थात कोपि जनः द्रष्टुं सह सामान्य एव किन्तु तस्य विश्लेषणं किञ्चित् विशेषरूपेण यदा करोति अतिशयत्वेन दर्शयति तादृशः यः प्रयोगः अर्थात् तादृशं यत् कथनं तत्र अतिशयोक्ति इति अलङ्कारः दृश्यते इदानीं वयं किञ्चित् फलकं पश्यामः अत्र वाक्यद्वयं लिखितमस्ति प्रथमं वाक्यं सिंहः आगच्छन अस्ति सिंहः आगच्छन अस्ति अत्र यदि वयम सामान्यं पश्यामः सिंहः नाम पशुः आगच्छति इति भवति किन्तु काव्ये कदाचित् किं भवति एकः तादृशः जनः यस्य क्रोधः अधिकः अस्ति यः बहु क्रोधी अस्ति सः यदा आगच्छति पुनः सः जनः किञ्चित् पराक्रमशाली अपि अस्ति तादृशस्य कृते सिंहः इति पदस्य प्रयोगः कृतः अतः अत्र तस्य मनुष्यस्य कृते सिंहः इति पदस्य प्रयोगः यदा कृतः तदा तस्य कृते अतः अतिशयोक्तिः दृश्यते इदानीं द्वितीयं वाक्यं पश्यामः पश्य नीलोत्पलद्वन्द्वम् अत्र नीलोत्पलद्वन्द्वम् इत्यस्य आशयः भवति सामान्यतया एकस्य अक्षिद्वयं अक्षिद्वयं तादृशमस्ति यथा नीलम् उत्पलं भवति नीलुत्पलस्य सौन्दर्यम् एकस्य मनुष्यस्य अथवा एकस्याः महिलायाः नेत्रे दृश्यते अतः तस्य स्थाने नेत्रद्वयोः स्थाने निलुत्पलद्वन्द्वम् इति प्रयोगः दृश्यते एवमेव यदा वयं वाक्यानां विश्लेषणं कुर्मः तदा एकः अंशः अस्माकं पुरतः आगच्छति सः अंशः एवं भवति अतिशयुक्तिः इति अलङ्कारे उपमानः यः भवति अर्थात् येन सः सादृश्यम् आनयति अर्थात सह उपमान उपमेयम गिलती अर्थात उपमान तत्र भवति किंतु उपमेयस्य से तत्र दृष्टि ही न भवति तस्मिन् वाक्ये उपमेयः न भवति न दृश्यते किंतु उपमान तत्र दृश्यते यथा वयम् वाक्यद्वये प्राप्तवन्तः इदानीं एतस्य किंचित् विश्लेषणम् इतोपि प्राप्तुं

किन्तु यद्यपि गजः इव स्थूलः अस्ति तथापि सः गजः नास्ति किन्तु अस्मिन् वाक्ये किं दर्शयति सः मनुष्यः गजः इति दर्शयति अतः तत्र गजः याति इति तस्य प्रयोगः दृश्यते अर्थात् अत्र उपमानस्य प्रयोगः दृश्यते उपमेयः सः मनुष्यः अत्र न दृश्यते

सामान्य अर्थ किंतु अस्मिन वाक्ये सह अर्थ नास्ति अस्मिन वाक्ये एतादृशः अर्थः आगच्छति यत्र एकः तादृशः मनुष्यः यः बहु क्रोधी अस्ति यस्य व्यवहारः व्यग्रः इव अस्ति अतः तस्य मनुष्यस्य कृते व्याघ्रा इति पदस्य आधारेन आह्वानं करोति अतः वदति व्याघ्रं मां कोपय अतः बाघ को उत्तेजित न करो मनुष्यं दृष्ट्वा एतस्य प्रयोगः कृतः अनन्तरं तृतीयं वाक्यं पश्यामः तिमिंगिलस्यस्य तृप्तिः एव नास्ति अत्र तिंगिल मत्स्य विशेषः सामान्यतया यदा मत्स्यं खादन्ति तस्य खादती अर्थः भिन्न एव किन्तु अत्र यः स्वीकृत्य किमपि कार्यं करोति तादृशस्य कृते तिमिङ्गिलस्य इति प्रयोगः कृतः अतः तस्य जनस्य अत्र अतिशयोक्तिः दृश्यते अनन्तरं चतुर्थे वाक्ये शरो अयं भवन्तम् एव लक्षीकृत्य प्रयुक्तः अत्र अयम् इत्यस्य अर्थः किं भवति शरः अर्थात् भवन्तं लक्षीकृत्य भवन्तं दृष्ट्वा एषा वाणी उक्ता वाणी एव सररूपेण अत्र प्रयुक्ता अतः वाण्याः अतिशयुक्तिः अत्र दृश्यते अनन्तरं कर्णेन दत्तम् एतत् कर्णेन दत्तम् एतत् एतस्य सामान्यः अर्थः तु भिन्नः अस्ति करना हाइति एका हास्ति महाभारते वयम तस्य नाम प्राप्तुमा हा बहु दानवी रहा अस्ति तिवयम जानी मा करना सद्रिशा एका जना हा यहा दानम करोति तस्या कृत्य एतस्या वाक्यस्य प्रयुगा दृश्यते अस्मिन्वाक्ये यहा दानकर्ता अस्ति स्य व्यवहारस्य कृते कर्णः इति पदस्य प्रयोगः अतः तत्र अतिशयुक्तिः दृश्यते यतुहि कर्णसदृशः कोपि नास्ति इति अपि अस्माभिः श्रुतम् एवमेव वयम् अतिशयोक्ति इति अलंकारस्य सामान्यं परिचयं प्राप्तुमः इदानीम् एकस्य नूतनस्य अलंकारस्य विषये वयम् पठामः एषः अलङ्कारः भवति अर्थान्तरन्यासः इति अत्र अर्थान्तर इत्यनेन वयं प्रायेण अनुमानं कर्तुं शक्नुमः एतस्य कः अर्थः इति अर्थान्तरः अर्थात् यः अर्थः अस्ति तस्य भिन्नतया प्रतिपादनं वयं सामान्यम् अर्थं ज्ञातुं शक्नुमः एवमेव अस्तिवा इति ज्ञातुम वयम् एकस्य वाक्यस्य आधारेन पठनं कुर्मः हनुमान अबधिम् अतरत हनुमान अबधिम् अतरत इति प्रसिद्धं वाक्यं अर्थात् एतद् विशेषं वाक्यं वर्तते अनन्तरं दुष्करं किम् महात्मनाम इति प्रश्नः अर्थात एकस्य विशेष वाक्यस्य आधारेन एकस्य सामान्य वाक्यस्य प्रतिपादनं यत्र क्रियते तत्र अर्थांतरन्यासः इति अलंकारः दृश्यते अस्मिन् वाक्यद्वये हनुमान् अब्धिम् अतरत् इति विशेषं वाक्यम् अर्थात् विशेषः प्रसङ्गः तस्य प्रतिपादनं सामान्येन वाक्येन कृतं दुष्करं किं महात्मनाम् एवं वयं द्रष्टुं शक्नुमः इदानीं द्वितीयम् उदाहरणं पश्यामः अत्र एकः श्लोकः हा लिखितः अस्ति गुणवज्जनसंसर्गात् याति नीचोपि गौरवं पुष्पमालानुषङ्गेण सूत्रं शिरसि धार्यते यदि वयम् एतस्य श्लोकस्य अर्थं पश्यामः तदा स्वयमेव अस्य अलङ्कारस्य ज्ञानम् अस्माकं भविष्यति अत्र प्रथमे वाक्यं लिखितं वर्तते यदि गुणवान् कोपि जनह भवति तेन सह नीचः गोपि भवति तदा गुणी जनस्य संगसर्गेण नीचः अपि गौरवम् प्राप्तनोति इति एकं वाक्यं वर्तते एतत् सामान्यं वाक्यम् एतस्य सामान्यस्य वाक्यस्य समर्थनं करोति अधस्तनं द्वितीयं वाक्यम् द्वितीयं वाक्यं किमस्ति पश्यामः पुष्पमालानुषङ्गेण सूत्रं शिरसि धार्यते अर्थात् वयम् एवमेव सूत्रं शिरसि न धरामः किन्तु यदा पुष्पमाला अस्माकं शिरसि भवति तदा मालायां सूत्रमपि भवति अतः पुष्पमालया सह सूत्रमपि शिरसि वयं धारयामः अतः उपरितनं यत् वाक्यमस्ति तस्य सामान्यवाक्यस्य समर्थनं द्वितीयं विशेषवाक्यं करोति एवमेव एव वयम् अत्र अर्थान्तरन्यासस्य लक्षणं प्राप्नुमः इदानीं वयम् अस्मिन् पुस्तके दत्तानां वाक्यानां किञ्चित् अध्ययनं कुर्मः कथम् एतेषु वाक्येषु अर्थान् उत्तरन्यासस्य अलङ्कारस्य प्रसक्तिः दृश्यते प्रथमे वाक्ये अगस्त्यः समुद्रम् अपिबत् किम् असाध्यं महात्मनाम् एतद्वाक्यं प्रायेण एतेन वाक्येन सह मिलति अत्र अगस्त्यः समुद्रम् अपिबत् इति विशेषं

अगस्त्यः यदि समुद्रं पातुं शक्नोति तर्हि महात्मनः किं किं साधयेतुं न सक्नुवन्ति एवं दर्शयति अनन्तरं द्वितीयं वाक्यं पश्यामः भ्रष्टः सः आरक्षकायहि गृहीतः लवणं पीतवान् जलं पिबेत् एव अत्र कथं भवति भ्रष्टः यः व्यक्तिः अस्ति सः आरक्षकैः गृहीतः इति सामान्यं वाक्यम् एतस्य वाक्यस्य समर्थनं विशेषवाक्येन कृतम् अर्थात् एतावत्पर्यन्तं वयं ज्ञातवन्तः क्वचित् विशेषवाक्यस्य समर्थनं सामान्यवाक्येन जातम् अपि च क्वचित् सामान्यवाक्यस्य समर्थनं विशेषवाक्येन जातम् एतादृशं येषु येषु स्थानेषु भवति तत्र अर्थान्तरन्यासः इति अलङ्कारः भवति इति तु स्पष्टमेव अनन्तरम् इतोपि एकं वाक्यं पश्यामः जनकः अष्टावक्रं सत्कृतवान् अग्रिमे अस्ति महात्मानः खलु गुणग्राहिणः विशेषं वाक्यं तस्य समर्थनं महात्मानः खलु गुणग्राहिणः एतेन कृतम् अर्थात् एतस्य आधारेण प्रथमवाक्यस्य आधारेण द्वितीयवाक्यस्य अत्र प्रसक्तिः अभवत् चतुर्थं पश्यामः अप्यसाराणां सहमतिः कार्यसाधिका त्रिनेरे रारभ्यते रज्जुः तया नागोपि बध्यते अत्र सामान्यं वाक्यं पूर्वं दृश्यते तस्य विशेषवाक्येन समर्थनं तस्य आधारेन तस्य वाक्यस्य महत्त्वं दर्शयितुं प्रथमवाक्यस्य महत्त्वं दर्शयितुं द्वितीय वाक्यस्य अत्र प्रयोगः कृतः पुनः निधिप्राप्तिया निर्धनः धनिकः अभूत दैवं अनुकूलं चेत् किम् न साध्यते अत्र प्रथमं वाक्यं सामान्यं वाक्यं निधिप्राप्तिया निर्धनः धनिकः अभूत निर्धनः धनिकः अभूत इति सामान्यं वाक्यम् एतस्य वाक्यस्य समर्थनम्, द्वितीयं वाक्यं करोति द्वितीयं वाक्यं अस्ति रूढं वाक्यं दैवं अनुकूलं चेत् किम् न साध्यते वयम् तादृशस्य प्रयोगं नित्यं कुर्मः तस्य उदाहरणं पूर्ववाक्ये दृश्यते अतः एवमेव वयम् अर्थांतरन्यासस्य अलंकारस्य विषये ज्ञातुं शक्नुमः एतस्य आधारेण वयम् अग्रे यदा श्लोकस्य काव्यस्य अध्ययनं कुर्मः तदा साक्षात् अस्माकं मनसि आगच्छति तत्र अथवा तेषु श्लोकेषु कः अलङ्कारः दृश्यते इदानीं वयं पञ्चमम् अलङ्कारं पश्यामः श्लेषालङ्कारः कथम् अस्ति तस्य विश्लेषणं वयम् एवं प्नुमः कादम्बरीरसज्ञानाम् आहारोऽपि न रोचते यदि वयम् एतस्य वाक्यस्य सामान्यदृष्ट्या पश्यामः तर्हि एवं सामान्यः अर्थः आगच्छति कादम्बरीरसज्ञानाम् अर्थात् अत्र कादंबरी इति एकम पदम अस्ति कादंबरी इति एकम गद्य काव्यम अस्ति यस्य प्रणेता बाणः अस्ति तस्य कादंबरी ग्रंथस्य रसज्ञानाम अर्थात रसज्ञः कादंबरी, कादंबरी रसस्य ज्ञानं येशाम वर्तते ते कादम्बरी रसज्ञाः इति षष्ठी विभक्ते हैं बहुवचनमत्र दृश्यते कादम्बरी रसज्ञानाम् अर्थात ये कादम्बरी ग्रंथस्य रसम जानन्ति तेषां किमस्ति आहारो अपि न रोचते तेषां कृते आहारः अपि न रोचते अर्थात ये कादंबरी ग्रंथस्य अध्ययनं सम्यक् कृतवन्तः तस्य रसस्य आस्वादनं कृतवन्तः रसं ज्ञातवन्तः तेषां कृते अन्यः आहारः न रोचते इति एतस्य वाक्यस्य सामान्य अर्थः किन्तु एषः एव वा एतस्य वाक्यस्य अर्थः नास्ति एतस्य वाक्यस्य इतोपि एकः भिन्नः अर्थः दृश्यते कः सः अर्थः पश्यामः कादम्बरी इत्यस्य भिन्नः अर्थः भवति मदिरा इति मदिरा अर्थः मद्यम इति सामान्यं वयं प्रयोगं कुर्मः तर्हि कथम् एतस्य अर्थः आगच्छति कादम्बरी रसज्ञानां ये कादम्बर्याः रसं जानन्ति अर्थात् कादम्बर्याः रसप्रियाः सन्ति ये तेषां कृते आहारः अपि नरोचते अर्थात मदिराम ये पीबन्ति तेषां कृते अन्यः आहारः नरोचते इति अपि अर्थः अत्र दृश्यते अनेन वयम् एकम् अर्थं प्राप्तुं शक्नुमः एतादृशं वाक्यं यदि वर्तते यत्र केनचित शब्देन भिन्नभिन्न अर्थाः आगच्छन्ति एकम् एव पदं भिन्नं भिन्नम् भिन्नम अर्थं द्योतयति तत्र श्लेषालङ्कारः भवति इदानीं वयं द्वितीयं वाक्यं पश्यामः माघे मेघे गतं वयः इति वाक्यम वर्तते अत्र सामान्य अर्थः एवं भवति माघे अर्थात माघः नामनः एकः कविः अस्ति तस्य एकम् काव्यम् अस्ति माघकाव्यम् अतः माघे इति तस्य माघकाव्यम् इति प्रयोगः दृश्यते अतः माघ अर्थकाव्ये पुनः मेघे अर्थ मेघदूत एक का्यमस्ट मेघदूत कथन अेघे की प्रयोग दृश्य है अर्थ मघे अर्थकाव्ये अर्थात मेघे अर्थ मेघदूते ग इति वय आयु अस्मक यहाँ वय अस्ति वय अस्त जीवनस्य जीवन साम वर्था अस्माक वय कु मेघे मघे अर्थ मेघस्य अध्ययने अर्थात मेघदूतस्य अध्ययने तथा माघ काव्यस्य अध्ययने वयः गतम इति सामान्यः अर्थः अस्ति इतोपि एकः आत्र अर्थः दृश्यते अत्र मेघे इति एतस्य सामान्यः अर्थः अस्ति मेघः इति एकः अर्थः माघे इत्यस्य अर्थः भवति माघमासे माघमासे मेघे वयः इत्यस्य किं भवति पक्षिविशेषम् अत्र योजयन्ति माघमासे मेघे पक्षी, पक्षी गच्छति अस्मिन् अर्थे वयम् एतस्य अर्थं प्राप्नुमः यद्यपि सामान्य अर्थः एषः एव अस्ति किन्तु वयं संस्कृतस्य छात्राः अतः साक्षात् अस्माकं मनसि कः आगच्छ कः अर्थः आगच्छति माघकाव्ये मेघकाव्ये अध्ययनसमये एव अस्माकं वयः गतः इति अस्माकं सामान्यं चिन्तनम् आगच्छति तस्य भिन्नार्थः एषः अपि अस्ति एवं वयं पदानां प्रयोगद्वारा भिन्नं भिन्नम् अर्थं तत्र ज्ञातुं शक्नुमः एवं श्लेषालङ्कारस्य लक्षणं वयं प्राप्तुं शक्नुमः इदानीं वयम् एकम् उदाहरणं पश्यामः सर्वदो माधवः रक्षतु इति एकं वाक्यमस्ति यदि वयं सामान्यं पश्यामः सर्वदः माधवः रक्षतु अर्थात् सर्वदः इत्युक्ते यः ದ ಸಹ ಮಾಧವ ಮಾಧವ ಇಸ್ಯ ವಿಶೇಷ ವರ್ತದೆ ಸರ್ವ ಮಾಧವ ರಕ್ಷತು ಅಧವ ಇಸ್ಯ ವಿಷ್ಣು ಇರ್ಥ ಅಸ್ತಿ ಅಷ್ಟು ರಕ್ಷ ಅರ್ಥ ಯದಿ ವಯ ಮೇಲಯ ಲಿಖಾ ಸರ್ವೋ ಮಾಧವ ರಕ್ಷತು सर्वदो माधवः इति पदं वयं योजयित्वा लिखामः तर्हि तस्य विच्छेदं यदि एवं कुर्मः सर्वदा उमाधवः रक्षतु सर्वदा अर्थात् नित्यं सर्वस्मिन् दिने उमाधवः उमायाः पतिः उमायाः पतिः रक्षतु अर्थात् शिवः रक्षतु रक्षत अर्थ अभी आग्छति वो भिन्नं प्रयोगण भिन्न भिन्न अर्थ प्राप्त शक् अत्र प्रसक्ति अनतर राजा हरती अशेष अंश दृश्य दृश्यते राजा मृदुलैहि करैः इति मृदुलैः करैः राजा इत्यनेन वयम् अत्र अस्मिन् वाक्ये चन्द्रमा इत्यपि चिन्तयितुं शक्नुमः चन्द्रमा मृदुलैः करैः अत्र मृदुलैः किरणैः जनानां हृदयं हरति इति अर्थं प्राप्नुमः अनन्तरम् इतोपि अर्थं वयं प्राप्नुमः कश्चन राजा

वयं मृदुलैः करैः एतयोः द्वयोः शब्दयोः माध्यमेन भिन्नं भिन्नम् अर्थं प्राप्तुं शक्नुमः अनन्तरं नीलकण्ठो विराजते इति एकं वाक्यं वर्तते अत्र नीलकण्ठः इत्यस्य वयं सामान्यम् अर्थं पश्यामः नीलकण्ठः अर्थात् शिवः इति शिवः विराजते इति एकः अर्थः हा। द्वितीयः अर्थः अस्ति नीलकण्ठः इत्युक्ते मयूरः अस्ति अतः नीलकण्ठः इत्यस्य पदस्य अर्थद्वयम् अस्मिन् वाक्ये वयं प्राप्नुमः अनन्तरं वृद्धिं को वा न वाञ्छति यदा वयं धनं कस्मैचित् दद्मः तस्य धनस्य एकं करं कररूपेण वयं व्याजं स्वीकुर्मः तद् कः न इच्छति इति अर्थः अपि अत्र आगच्छति अनन्तरं माधवं सेवते लोकः इति पञ्चमं वाक्यं वयं प्राप्नुमः अत्र माधवम् इत्यस्य अर्थः भवति विष्णुं कः न पूजयति अर्थात्

यत वसंत ऋतूम कहा न इच्छति माधवम कहा न इच्छति इति अयम भावः अत्र आगच्छति एवं वयम एकस्य पदस्य द्वारा भिन्नं भिन्नं अर्थं प्राप्तुं समर्थाः येशू वाक्येषु एकेन पदेन भिन्न भिन्न अर्थानाम आगमनं भवति तत्र भवति इति अस्माभिः ज्ञातव्यम् एवं वयम् अस्मिन् पाठे अलंकाराणम् प्रारूपम् अलंकाराणम् लक्षणम् अलंकाराणम् प्रयोगः एतत् सर्वं ज्ञातवन्तः अग्रेपि वयम् यदा काव्यशास्त्रस्य अध्ययनं कुर्मः तदा यतेषाम् विषये स्पष्टता भविष्यति धन्यवादः